शिखराभ्यो जिगागं सदभ्यो मुखतां पतये नमो नमो सिंहदभ्यो नरसंसदभ्यो विक्रन्तानां पतये नमः नमः घृणे घृणे गिरीचराय कलञ्चानां पतये नमो नमः युगमद्भ्यो धन्वायभ्यश्च नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च नमो नमः आयतभ्यो शतभ्यश्च नमो नमो विस्तृतभ्य विद्यभ्यश्च नमो नमः स्वपदभ्यो जाग्रतभ्यो नमो नमः शयानेभ्यः आसीनेभ्यश्च नमो नमः तिष्ठितेभ्यो तावदेभ्यश्च नमो नमः सभाभय सभापतिभ्यश्च नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च नमो नमः आद्यादिनीभ्यो विजयन्तीभ्यश्च नमो नमः उगणाभ्य श्रीगुणतिभ्यश्च नमो नमो गणेभ्यः गणपतिभ्यश्च नमो ग्रासेभ्यो ग्रासपतिभ्यश्च नमो नमो ग्रस्तेभ्यो ग्रस्तपतिभ्यश्च नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च नमो नमः सेनाभ्यः सेनानिभ्यश्च नमो नमो रथिभ्यो अरथेभ्यश्च नमो नमः क्षत्रिभ्यः सङ्गृहीतृभ्यश्च नमो नमो महद्भ्यो अर्भकेभ्यश्च नमो नमः नमः तक्षभ्यो रथकारेभ्यश्च नमो नमः कुलालेभ्यः कर्मालेभ्यश्च नमो नमो विघातेभ्यः पुञ्जिष्टेभ्यश्च नमो नमः अश्वनिभयो मृगेभ्यश्च नमो नमः स्वभ्यः स्वपतिभ्यश्च